श्रोतुं शक्यते वा सर्वे? आरभामहे। आं महोदय। श्री हयग्रीवाय नमः। श्री गुरुभ्यो नमः। विधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः सप्तद्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि नवैव। एतावत्पर्यन्तः भागः अस्माभिः आलोकितः आसीत्। इदानीं तमोवाद आनन्तरिकः भागः नाम गुणविभागवाक्यम्। रूपरसगन्धस्पर्शसङ्ख्या परिमाणपृथक्त्वसंयोगविभागपरत्वापरत्व गुरुत्व स्नेह शब्द बुद्धि सुखदुःखेच्छा द्वेषप्रयत्न धर्माधर्मसंस्काराः चतुर्विंशतिर्गुणाः। पूर्ववत् रूपञ्च रसश्च गन्धश्च स्पर्शश्च अन्ततः अन्ते धर्मश्च अधर्मश्च संस्कारश्च रूपरसगन्धे इत्यादि धर्माधर्मसंस्काराः इति अत्रापि पुनः चकार बहुधो द्वन्द्वः इति द्वन्द्वसमासः। उभयपदार्थप्राधान्यं नाम अत्र सर्वपदार्थप्राधान्यम् इति वयं ज्ञातुं शक्नुमः। एते सर्वेपि प्रधानाः। एतेषां सर्वेषां च गुणत्वम्। अतः अग्रे चतुर्विंशतिः इति संख्यावाचकः शब्दः। एते चतुर्विंशतिसङ्ख्याकाः गुणाः नाम गुणत्वजातिः रूपादि चतुर्विंशतिव्याप्ता। अधिकसङ्ख्याव्यवच्छेदः न्यूनसङ्ख्याव्यवच्छेदो वा भवति इति विचारः एकः वर्तते एव। तथापि पदार्थत्वं द्रव्यादिसप्त अन्यतमत्वव्याप्तम् इत्याकारकव्याप्तिलाभाय चतुर्विंशति तत्र सप्त इति संख्यावचनम् इत्युक्तं खलु। तद्वत्रापि गुणत्वं रूपादिचतुर्विंशत्यन्यतमव्याप्तम् इति व्याप्तिलाभाय। यत्र यत्र गुणत्वं तत्र तत्र रूपाद्यन्यतमत्वं, यत्र यत्र रूपाद्यन्यतमत्वं तत्र तत्र गुणत्वम् इति समव्याप्तिः। एतादृशव्याप्तिलाभाय एव अत्र पुनः संख्यावाचकः शब्दः। अत्र एते तु गुणाः वयं लौकिकाः कदाचित् केवलं भौतिकरूपेण उपस्थाप्यमानान् पदार्थान् एव पदार्थशब्देन व्यवहरामः। परन्तु शास्त्रे पदस्य अर्थः पदार्थः इत्युक्तत्वात् यस्य कस्यापि प्रयुक्तस्य पदस्य यः अर्थः बुद्धिगोचरः भवति सः पदार्थः।
गुणाः संस्कारः गुणः परिमाणं संयोगः परत्वम् अपरत्वं गुरुत्वं बुद्धिः सुखम् इत्यादयः एते सर्वेऽपि पदार्थाः गुणरूपः पदार्थः एषः। एवमेव अग्रे जातिः अपि एकः पदार्थः सामान्यशब्देन उच्यते। अभावः अपि एकः पदार्थः। समवायाख्यः कश्चन सम्बन्धविशेषः सोऽपि एकः पदार्थः। नाम तस्य पदस्य प्रयोगेण कश्चन अर्थविशेषः उपस्थापितः भवति। सः अर्थविशेषः एव पदार्थः। एवं सुखशब्दप्रयोगेण दुःखशब्दप्रयोगेण इच्छा द्वेषादि पदप्रयोगेण गुरुत्वद्रवत्वशब्दप्रयोगेणापि कश्चन अर्थविशेषः प्रतीतो भवति। अतः एते पदार्थाः गुणरूपाः पदार्थाः। इत्येवं रूपेण एतेषां गुणरूपेण व्यवहारः नाम गौणाः इत्यर्थः। नाम मुख्यम् आश्रित्य वर्तन्ते, प्रधानम् आश्रित्य वर्तन्ते। मुख्यं तु पूर्वं प्रोक्तं द्रव्यं, तादृशं द्रव्यम् आश्रित्य वर्तन्ते इति कृत्वा एते गुणाः इति व्यवह्रियन्ते। गुणत्वजातिमन्तः गुणाः। गुणत्वजातिमत्वं गुणसामान्यलक्षणम्। रूपादिषु सर्वत्रापि गुणत्वजातिः वर्तते। अतः एते गुणाः एते द्रव्यमाश्रित्य भवन्ति। अतः एते गौणाः गुणाः इति व्यवह्रियन्ते। रूपरसादयः भौतिकान् एतान् द्रव्यपदार्थान् आश्रित्य भवन्ति। रूपं पृथिव्यां वर्तते, तेजसि रूपं वर्तते, जले रूपं वर्तते। अतः रूपम् इत्याकारकः गुणः पृथिव्याख्यं जलाख्यम् एवमेव अग्निः तेजः इत्याकारकं च द्रव्यमाश्रित्य वर्तते इति कृत्वा सः रूपाख्यः गुणविशेषः इति कथ्यते। एवमेव सर्वे चतुर्विंशतिसङ्ख्याकाः सर्वेपि बुद्धिः आत्मानमाश्रित्य भवति। द्रव्याणि यानि नवप्रोक्तानि पूर्वं तत्र तेजो वायुवाकाशकालदिगात्ममनांसि तत्र आत्मा आत्मनि बुद्ध्यादयः गुणाः बुद्धिः सुखं दुःखम् इच्छा द्वेषः प्रयत्नः धर्मः अधर्मः धर्मः अधर्मः चेत् पुण्यं पापम् एवमेव संस्कारः एते सर्वेऽपि गुणाः आत्मनि भवन्ति। आत्मानमाश्रित्य इमे गुणाः वर्तन्ते इति कृत्वा आत्माख्यद्रव्यमाश्रित्य वर्तन्ते। यथा कथमपि
एते सर्वेऽपि गुणाः द्रव्यमाश्रित्य एव भवन्ति। अतः द्रव्याश्रयत्वमपि एतेषाम् एकं लक्षणं गुणानाम्। अतः गुणत्वजातिवत्वं द्रव्याश्रयत्वं वा गुणसामान्यलक्षणम्। अत्र सहज सुलभरूपेण बोधः भवति इति कृत्वा न पदकृत्यं नापि च न्यायबोधिनी व्याख्या। अग्रे च पुनः कर्मविभाजकवाक्यम्। चतुर्थः अयं पदार्थः कर्माख्यः। द्रव्यं गुणः तृतीयः अयं पदार्थः कर्माख्यः। द्रव्यं गुणः कर्म। कर्मत्वजातिमत्वं कर्म सामान्यलक्षणम्। यत्र गमनादिकर्म भवति क्रियाविशेषः भवति तत् प्रायः द्रव्य एव भवति। अतः कर्मापि द्रव्यमाश्रित्य भवति। द्रव्याश्रिते गुणे अपि कुत्रचित् कर्म भवति, तदपि वक्तुं शक्यते। अन्ततो गत्वा द्रव्याश्रितत्वं गुणेऽपि वर्तते, कर्मणि अपि वर्तते। एतानि च कर्माणि पञ्चप्रकाराणि: उत्क्षेपणम्, अपक्षेपणम्, आकुञ्चनम्, प्रसारणम्, गमनम् इति। अत्रापि पञ्च इति संख्यावाचकशब्दः प्रोक्तः। कर्मत्वम् उत्क्षेपणत्वाद्यन्यतमव्याप्तम् इति वक्तुं शक्यते। तथापि अत्र कर्मणि विभागः एव वर्तते, सः अन्यो न अनतिरिक्तः विभागः न। यथा गुणे विभागः, यथा च द्रव्ये विभागः। नवद्रव्याणि इति तथा अत्र कर्मविभागे न हि इत्थमेव एतावानेव इत्येवं रूपेण विभागः। कर्म इत्याकारकं तु एकमेव भवितुमर्हति, गमनम् इत्याकारकम्। उत्क्षेपणम् अपक्षेपणम् इत्यादिकं तु तस्य केवलं वैविध्यम् अवगन्तुं, तदीयं वैविध्यम् अवगन्तुमेव एवं रूपेण विभागः। वस्तुतः एतादृशः प्रकारविशेषः, नाम उत्क्षेपणम् अपक्षेपणं न भवति, अथवा अपक्षेपणं गमनं न भवति, अथवा गमनम् उत्क्षेपणादिकं न भवति इत्येवं रूपेण पृथक् पृथक् विभज्य उपपादनं शक्यं नास्ति। केवलं बुद्धिविशेषः, वैशद्यं, कर्मविषये किञ्चिदिव विशदज्ञानं भवतु इति मनसि निधाय एव उत्क्षेपणादिविभागः पञ्चधा अत्र प्रदर्शितः। यतोहि उत्क्षेपणम् अपक्षेपणम् आकुञ्चनम् प्रसारणम् गमनम् इत्युच्यते। उत्क्षेपणादिकमपि एकरीत्या एकं गमनमेव।
अतः उत्क्षेपणादयः अपि सर्वे गमने एव अन्तर्भवन्ति। तदानीं पृथग्रूपेण उत्क्षेपणम् अपक्षेपणम् इत्यादि कथनस्य विभज्य प्रतिपादनस्य आवश्यकता न भवति, अपेक्षा न भवति, जरूरत्। अतः अत्र एषः विभागः बुद्धौ विशदता आपादनार्थमेव, न तु अयं विभागः अन्यून अनतिरिक्तः विभागः। पश्यन्तु अत्र उत्क्षेपणम् ऊर्ध्वगमनम् इत्यर्थः। ऊर्ध्वं क्षिपति तदानीम् उत्क्षेपणम् इत्युच्यते। अधोमार्गे गच्छति चेत् अपक्षेपणम् इत्युच्यते। एवमेव आकुञ्चनम्, आकुञ्चनमिति चेत् विकसितस्य तस्य अन्तर्मुखे आगमनम्। यथा विकसितं पुष्पं आकुञ्चितं भवति मध्याह्नोत्तरकाले सूर्यस्य आतपस्य घर्मकारणेन। एवमेव यदा च सूर्यः उदेति तदानीं पुष्पाणि विकसन्ति। विशिष्टरूपेण कमलपुष्पं विकसितं भवति, विकासः। बहिर्देशे नाम किञ्चिदिव अन्तः निलीनं यत् दलविशेषादिकं वर्तते तत् बहिः प्रसारितं भवति। तदानीं प्रसारणम् इत्युच्यते। वस्त्रं परिपूर्णरूपेण फोल्ड् कृत्वा इति उच्यते खलु, तत् योजितं तदानीम् आकुञ्चितम्। आकुञ्चितस्य वस्त्रस्य पुनः प्रसारणं भवति। नाम वस्त्र अवयवस्य अथवा पुष्प अवयवस्य अन्तर्मुखगमनं बहिर्मुखगमनम् इत्येव खलु प्रसारण आकुञ्चनयोर्मध्ये भेदः। परन्तु उभयत्रापि गमनं तु वर्तते एव। एवमेव ऊर्ध्वगमनम् अधोगमनम् इत्युक्तत्वात् उत्क्षेपण अपक्षेपणयोः मध्येपि गमनम् अस्ति। अतः पञ्चधा विभागः क्रियते चेदपि सर्वेपि गमने अन्तर्भवन्ति। गमनं नाम किम्? पूर्वदेश विभागपूर्वक उत्तरदेश संयोगानुकूल व्यापारम्। ऊर्ध्वगमन व्यापारः उत्क्षेपणम्, अधोगमन व्यापारः अपक्षेपणम्। उभयत्रापि गमनं तु अस्त्येव। ऊर्ध्वं गच्छति गमनम्, अधो गच्छति गमनम्, सर्वत्रापि गमनं तु अस्त्येव। गमनं च पूर्वदेश विभागपूर्वक उत्तरदेश संयोगः। अहं देवालयं गच्छामि तदानीमपि पूर्वदेशभूतं यत् गृहं वर्तते तत् परित्यज्य उत्तरदेशभूतः यः आलयविशेषः मन्दिरमस्ति तस्य संयोगं प्राप्नोमि। तावता गमनं पूर्णम्। तत् मनुष्यस्य यस्य कस्यापि वा प्रत्येकपादपरिस्पन्देऽपि वर्तते। पूर्वपादं परित्यज्य पूर्वपादं पूर्वस्थानात् परावर्त्य उत्तरस्थानं नेष्यति। उत्तरस्थाने संयोगम् आवापयति। तदानीं गमनमित्युच्यते। अन्यथा गमनशीलः इत्येव वक्तुं न शक्यते।
एतेषु चतुर्षु अपि पूर्वं प्रोक्तेषु उत्क्षेपणादिषु गमनभावः तु वर्तते एव। अतः कर्म इति चेत् एकमेव भवति। चत्वारि इति वा पञ्च इति वा न भवेत्। एवमेव कारिकाकारः अन्यत्र भ्रमणं रेचनं स्यन्दनम् ऊर्ध्वज्वलनं तिर्यक्गमनम् इत्येवं रूपेण पञ्चकर्माणि विभज्य बुद्धिवैशद्य करणाय उपपादयति। भ्रमणं वर्तुलरूपेण गमनं, रेचनं बहिर्निष्कासनं, स्यन्दनं जलादीनां प्रवाहः, ऊर्ध्वज्वलनम् अग्नेः उपरिष्टाद्गमनं ज्वालारूपेण, तिर्यग्गमनं प्राणिनां गमनं तिर्यग्गमनं, उष्ट्रादीनां गोमहिषादीनां च गमनं तिर्यग्गमनम्। एतान्यपि पञ्चविधानि कर्माणि आलोक्यन्ते, येषु च गमनमेव प्रधानम्। पूर्वं प्रोक्तेषु पञ्चस्वपि गमनं प्रधानम्, अत्रापि पञ्चसु गमनं प्रधानम्। अतः भ्रमणादीनामपि गमने अन्तर्भावः। एवमेव क्षेपणादीनामपि गमने एव अन्तर्भावः इति कृत्वा एकमेव कर्म इत्यायत्। सः कर्म यद्यपि एकमेव तथापि बुद्धिवैशद्य प्रापणाय एतादृशः एकः लघुप्रयोगः आचरितः कृतः इति वक्तुं शक्यते। एवं रूपेण पञ्चकर्माणि उत्क्षेपण अपक्षेपण आकुञ्चन प्रकारणानि, एवमेव भ्रमणं रेचनं स्यन्दनोर्ध्वज्वलनं तिर्यग्गमनम् इत्यादीन्यपि। अतः एतादृशं कर्म विभागवाक्यम् उपपाद्य अग्रे पुनः सामान्यं परिचाययति। समानानां भावः सामान्यम्। तद्ग्रीवादिमद्व्यक्तिषु घटेषु कश्चन समानः भावः वर्तते, स एव घटत्वभावः। आसनादिषु फलकादिषु कृष्णफलकादिषु च अन्यत्र पुस्तकादिषु समानेषु पुस्तकानि कदाचित् विभिन्नानि भवेयुः। तस्येत् टैटल् वर्तते, नाम तदाधारेण पुस्तकेषु भेदः। यच्च पुस्तकं तत्रत्य आकारः, तस्य आकारः तेनापि भेदः। प्रतिपाद्यमान विषय आधारेणापि पुस्तकेषु भेदः। परन्तु सर्वाण्यपि पुस्तकानि तु सत्यम्। यद्यपि विभिन्नानि तथापि समानतां पश्यामः चेत् पुस्तकम् इत्याकारकं यत् स्वरूपं वर्तते तेन ते सर्वेपि समाना एव भवेति। अतः समानेषु सर्वेष्वपि पुस्तकेषु विद्यमानः
परिशाखेष्वपि गुणेषु गुणत्वं समानम् अतः गुणत्वं जातिविशेषः सामान्यम् एवम् एतादृशं सामान्यं समानभावरूपेण विद्यमानं परापरभेदेन विभिन्नम् परं सामान्यम् अपरं सामान्यम् एतादृश परापरत्वविभागः तस्य देशव्याप्तिः या वर्तते तदाधारेण उपकल्प्यते पुस्तकत्वजातिः यद्यपि सर्वेष्वपि पुस्तकेषु वर्तते अतः यं कमपि पुस्तक आकारेण विद्यमानं समानाय्य परिचायति चेत् झटित्येव सः अवगच्छति तादृशस्य समानस्य भावस्य आधारेण एवमेव द्रव्येषु नवसु द्रव्यत्वम् नवद्रव्येषु अपि अन्यतमं प्रथमं च द्रव्यं पृथिवीद्रव्यं तादृश पृथिव्यां पृथिवीपदार्थेषु सर्वेष्वपि पृथिवीत्वं जातिविशेषः धर्मः सः समानो धर्मः पृथिवीपदार्थेषु विद्यमानः समानो धर्मः इदानीम् एतादृश पृथिवीत्वम् एवञ्च द्रव्यत्वम् इति अनयोर्मध्ये परसामान्य अपरसामान्य भेदः उदाहरणार्थं पृथिवीत्वं केवलं पृथिव्यां भवति तदेव द्रव्यत्वं द्रव्ये अस्ति तत्र सन्देहो नास्ति नवस्वपि द्रव्येषु भवति पृथिव्यां जले तेजसि वायौ आकाश आत्ममनांसि तावत्पर्यन्तेषु सर्वेष्वपि नवसु द्रव्येषु द्रव्यत्वं भवति नवसु द्रव्येषु द्रव्यत्वं नवद्रव्येषु अन्यतमपृथिव्यां पृथिवीत्वम् तदानीं पृथिवीत्वं पृथिव्यामेव द्रव्यत्वं पृथिवी इतरेष्वपि वर्तते पृथिवीेषु जलादिष्वपि वर्तते तत्तु द्रव्यत्वं यतोहि सर्वाण्यपि तानि द्रव्यतत्त्वानि अतः नवसु द्रव्येषु विद्यमान द्रव्यत्वापेक्षया पृथिवीत्वम् इत्याकारिका जातिः अल्पदेशीया अल्पव्याप्तिका तदपेक्षया पृथिवीत्वम् इत्याकारकं केवलं पृथिव्यां भवति तदानीं पृथिवीत्वम् अल्पदेशवृत्तिः द्रव्यत्वं पृथिव्यामपि वर्तते तद्विना द्रव्ये गुणे कर्मणि सामान्ये च वर्तते द्रव्ये गुणे द्रव्ये सर्वेष्वपि पदार्थेषु द्रव्यपदार्थेषु वर्तते
अपेक्षया पृथिवीत्वस्य अल्पाव्याप्तिः द्रव्यत्वस्य नवसु द्रव्येषु विच्युक्तत्वात् अधिकाव्याप्तिः तथा उक्तम् अल्पदेशवृत्तिः अपरसामान्यम् अधिकदेशवृत्तिः यत् अधिकदेशवृत्तित्वम् इत्याकारकं यद्वर्तते तदेव परं सामान्यम् परा जातिः अपरा इति चेत् सा अवरा न्यूनदेशवृत्तिः जातिः यथा द्रव्यत्वं सर्वेषु नवसु द्रव्येषु वर्तते पृथिवीत्वं तु पृथिव्यामेव इति पृथिवीत्वापेक्षया द्रव्यत्वम् अधिकदेशवृत्तिजातिः द्रव्यत्वापेक्षया पृथिवीत्वम् अल्पदेशवृत्तिः जातिः इति तु उपपादयितुं शक्यते ज्ञातुं शक्यते अतः सामान्यं मिथ्याकारकं द्विविधं परसामान्यम् अपरसामान्यमिति तत्र पदकृत्यकारः अवस्थानसमये उपपादयति परसामान्य किमस्ति तत्र परसामान्यम् अपरसामान्यमित्यर्थः द्विविधम् इत्युक्तं खलु परमपरञ्चेति सामान्यं द्विविधम् इत्युक्तं खलु तद्वैविध्यं किम् इति चेत् परसामान्यम् अपरसामान्यमिति द्रव्यत्वं परसामान्यं पृथिवीत्वम् अपरसामान्यम् एवं रूपेण परापरविभागः शक्यः तत्र अग्रे परं नाम किं परत्वञ्च अधिकदेशवृत्तित्वम् अपरत्वञ्च न्यूनदेशवृत्तित्वम् अपराजातिः इति चेत् सा न्यूनदेशवृत्तिजातिः अधिकदेशवृत्तिः जातिः इति चेत् तदानीं सा परसामान्यशब्देन व्यवह्रियते इत्यर्थः परमपरञ्चेति द्विविधं सामान्यम् अनन्तरं विशेषः ततश्च समवायः अत्र द्रव्यं गुणः कर्म सामान्यम् इति आदिमाः चत्वारः पदार्थाः प्रधानाः अत एव पदानाम् आधारेण पदार्थत्वसिद्धिः पदानि सन्ति चेदेव खलु तस्य अर्थः तत्र पदान्यपि एतादृशानि द्रव्यवाचिपदानि गुणवाचीनि जातिवाचीनि एवञ्च कर्मवाचीनि च पदानि एतेषाम् आधारेण पदार्थः अपि द्रव्यं गुणः कर्म सामान्यम् इत्येवं रूपेण चत्वारि भवन्ति ततश्च एतेषां चतुर्णां मध्ये भेदसाधकः विशेषः
वस्तूनां मध्ये भेदसाधकः विशेषः विशिष्यते अनेन इति विशेषः एतस्य कारणेन एव परस्परं पदार्थयोः विशेषः भवति अतः विशेषः अयम् तद्भेदसाधकत्वं विशेषस्य कथं भेदं कथं साधयति विशेषः एषः विशेषाख्यः पदार्थः एव कथं भेदस्य साधनं करोति इति अंशम् एकस्य दृष्टान्तस्य आधारेण अवगन्तुं शक्नुमः सर्वेषां पदार्थानां परस्परं भेदः तत्तदवयवभेदात् अहमपि मनुष्यः अपरः अत्र उपविष्टः सोऽपि मनुष्यः मनुष्यस्य कर्णभूतं करचरणादिकं तत्रापि अस्ति अत्रापि अस्ति अतः उभावपि मनुष्यौ समानौ मानयोः मनुष्ययोः अपि आवयोः भेदः अस्ति वा न वा इति चेदस्ति कथं वर्तते सोऽपि जीवः कश्चन पुरुषः अहमपि तर्हि आवयोः अवयव सम्बन्धः यो वर्तते अवयवाः ये वर्तन्ते ते तु भिन्नाः अस्मदवयवरूपेण शरीररूपेण विद्यमान करचरणादिमत्वं यद् वर्तते तत् भिन्नम् एतादृशकरचरणादिकं तस्यापि अस्ति ममापि अस्ति परन्तु मम करचरणादीनां सर्वेषां सन्निवेशविशेषः तदीयकरचरणादीनां सन्निवेशविशेषः इति उभयमपि भिन्नमिति कृत्वा अवयवभेदात् भेदः इत्युच्यते द्रव्यं गुणात् भिन्नम् गुणः धर्मापेक्षया भिन्नः सामान्यम् एतेभ्यः आदिमेभ्यः पदार्थेभ्यः भिन्नम् तत् सः भेदः तत्तज्जात्या भवति द्रव्यं गुणापेक्षया भिन्नं कुतः द्रव्यत्वात् गुणः द्रव्याद्यपेक्षया गुणः कर्माद्यपेक्षया भिन्नः महोदय श्रूयते वा कथं विशिष्टे न श्रूयते वा भवान् गुणत्वधर्मः तत्तु कर्मत्वं धर्मः श्रूयते वा न वा परन्तु एक एव पदार्थः इदानीं गृह्यते मनुष्यौ इति तत्रापि सोऽपि मनुष्यः अहमपि मनुष्यः उभयत्रापि द्रव्यत्वं वर्तते पृथिवीत्वं वर्तते उभयत्रापि मनुष्यत्वं वर्तते अहं तस्मात् भिन्नः कथमिति चेत् मनुष्यत्वरूपधर्म सम्बन्धात् इति वक्तुं न शक्यते यतोहि उभयत्रापि मनुष्यत्वमेव अस्ति तदानीं किं वक्तव्यं तदीय अवयवसन्निवेशात् भेदः सः मनुष्यः एतस्मात् मनुष्यात् भिन्नः कुतः इति चेत् अवयवसन्निवेशात् नाम तत्तदवयवभेदात् इति वक्तुं शक्यते अवयवभेदात् पुरुषभेदः अन्यथा
भेदः एव शक्यः नास्ति पुरुषत्वस्यापि उभयत्रापि विद्यमानत्वात् दृष्टान्तरूपेण घटं स्वीकुर्मः चेत् घटत्वं यदस्ति तदाधारेण सर्वेपि घटाः समानाः अत्र घटचतुष्टयं वर्तते इति भावयामः तत्र द्वयोः घटयोः मध्ये भेदः साधनीयः सः घटः एतस्मात् घटात् भिन्नः कथम् इति चेत् घटस्य अवयवभूतः यः मृत्तिकाविशेषः वर्तते तदीय अवयवविशेषाः ये वर्तन्ते तेषां भेदात् भेदः घटः तस्मात् घटात् भिन्नः कुतः अवयवभेदात् नाम कपालभेदात् एक एव घटः तथापि अवयवभेदात् भेदः इति वक्तुं शक्यते कपालभेदात् भेदः तत्र घटे उपयुक्तः कपालः अत्र घटे उपयुक्तः कपालविशेषः अनयोर्मध्ये भेदः अस्ति अतः घटे भेदः घटस्यैव अवयवद्वयं कपालिकाद्वयमस्ति तत्र एकं कपालं स्वीकुर्मः तम् अपरेण कपालेन सह तोलयामः सः कपालः एतस्मात् कपालात् भिन्नः उत न भिन्नः इति वक्तव्यम् यतोहि पृथक् सृष्टिः अन्यत् एकम् एतत् तस्मात् सर्वथा भिन्नम् इति वक्तुं शक्यम् तदानीं तु तस्य अवयवस्य कपालः अपरात् कपालात् भिन्नो भवति कुतः इति चेत् कपालिकाभेदात् कपालस्य अवयवः कपालिका अतः कपालिकाभेदात् कपाले भेदः कपालभेदात् भेदः वाक्यः साक्षात् भेदः नास्त्येव साक्षात् भेदः कथमपि वक्तुं न शक्यते तदानीम् अवयवभेदात् अवयविभेदः एवमेव अन्ततो गत्वा परमाणुः अपरः यः परमाणुः पृथिवी परमाणुः अस्ति तस्मात् भिन्नः तत्र अवयवभेदात् अवयविभेदस्य किञ्चिदिव पारम्परिकक्रमेण वक्तव्यं चेत् अयं घटः तस्मात् घटात् भिन्नः कपालभेदात् अयं कपालः तस्मात् कपालात् भिन्नः कपालिकाभेदात् अच कपालः एतस्मात् कपालात् भिन्नः अवयवभेदात् तत्रैव पुनः सः पञ्चाणुकः एतस्मात् पञ्चाणुकात् भिन्नः चतुरणुकभेदात् एकः चतुरणुकः द्वितीयचतुरणुकात् भिन्नः ततः त्र्यणुकभेदः अयं त्र्यणुकः अपरस्मात् त्र्यणुकात् भिन्नः कथम् इति चेत् द्व्यणुकभेदः एषः द्व्यणुकविशेषः अन्यस्मात् तस्मात् द्व्यणुकविशेषात् भिन्नः कथम् इति चेत् परमाणुभेदात् तस्मिन् गणुके एतस्मिन् द्व्यणुके च विद्यमानं यत् परमाणुद्वयं वर्तते तदुभयमपि सर्वथा भिन्नम् अतः भेदः
परमाणुः एव घटस्य परमाणुः एव अन्यस्मात् भिन्नः इति चेत् परमाणुभेदात् परमाणोः भेदः अन्यस्मादिति वक्तव्यम् तदानीं तत्र अन्यः कोऽपि न किमपि वक्तुमेव न शक्यते परमाणु पुनः अवयवः इति चेत् तस्य परमाणुत्वमेव न सिद्ध्यति सः एकः पृथिवी परमाणुः अपरस्मात् पृथिवी परमाणोः परस्तात् सर्वथा भिन्नः कथम् इति चेत् तदानीं परमाणोः अपि अणुः कश्चन न उपपादयितुं शक्यते यदि उपपाद्यते तर्हि परमाणोः परमाणुत्वमेव न सिद्ध्यति तादृश परमाणुद्वयं पृथिवी परमाणुद्वयं तत्र भेदः कथम् इति चेत् सः भेदः विशेषादित्येव वक्तव्यं कश्चन विशेषः पूर्वतनं कश्चन विशेषः पूर्वं प्रोक्तात् तस्मात् भिन्नं भवति अतः परस्परं भेदः साधयितुं शक्यः एवं पृथिवीपरमाणावेव परमाणुद्वयभेदः तस्य अवयवात् पुनः इति वक्तुं न शक्यते अतः अन्यस्मादेव भेदः वक्तव्यः सः अन्यः कः इति चेत् सः कश्चन विशेषः एतस्मिन् पृथिवीपरमाणु कश्चन विशेषोऽस्ति यः अपरः पृथिवीपरमाणुः वर्तते तस्मात् भेदः वर्तते तत् किमर्थमिति चेत् विशेषात् कश्चन विशेषोऽस्ति तत्र अतः भेदः तर्हि विशेषात् भेदः इति चेत् विशेषे अपि पुनः प्रश्नः आयात् चेत् अयं विशेषः तस्मात् विशेषात् भिन्नः इति चेत् तत्र एतादृश अवयवधारा परम्परायाः पूर्णरूपेण विश्रान्तिः सः परमाणुः एतस्मात् परमाणोः परस्तात् भिन्नः कथमिति चेत् विशेषात् उभयत्रापि परमाणुविशेषे किञ्चित् वैशिष्ट्यं वर्तते विशेषाख्यः कश्चन पदार्थः विशेषस्य सत्त्वादेव सः विशेषः पुनः स्वप्रकाशः तस्य वैशिष्ट्यस्य अवगमनं न अपेक्षितं भौतिकरूपेण वयम् अवगन्तुमपि न शक्नुमः अतः एकः परमाणुः अन्यस्मात् परमाणोः परस्तात् भिन्नः कथमिति चेत् परमाणोः पुनः अवयवधारा न भवितुमर्हति इति कृत्वा विशेषात् इत्येव वक्तव्यम् अतः एकजातीययोः पदार्थयोः मध्ये अन्ते भेदसाधनार्थम् एकः एषः विशेषः अनिवार्यरूपेण अङ्गीकार्यः यस्य विशेषस्य आधारेण एव सर्वथा भेदसिद्धान्तः उपपन्नतरः भवितुमर्हति अन्यथा तु न अतः एषः विशेषः यः नित्यत्वादेव हेतोः नित्यद्रव्ये एव भवति अनित्यद्रव्येन पृथिव्यादिषु नित्यत्वं न
परमाणुषु नित्यत्वम् एवमेव आकाशादिपञ्चकम् आकाशकालदिकात्ममनांसि पञ्च अतः ते तदाकाशादिपञ्चकं नित्यं तत्र वर्तते एवमेव पृथिवी आपः तेजः जलं तेजः वायुः एतेषां सर्वेषां च यद्यपि अनित्यत्वं परन्तु तत् परमाणूनां च तु नित्यत्वम् पृथिवी परमाणुः जलपरमाणुः तेजःपरमाणुः एवञ्च वायुपरमाणुः एतेषां चतुर्णामपि परमाणूनां नित्यत्वात् येषु परमाणुषु अयं विशेषः वर्तते अतः एषः विशेषः नित्यद्रव्यवृत्तिः इति कथ्यते एवं परस्परभेदसाधकः द्वयोः पदार्थयोः परमाणोः नित्यद्रव्ययोः मध्ये विद्यमानं भेदविशेषम् एतत् ख्यापयति अतः एषः विशेषः नित्यद्रव्यवृत्तिः एवं नित्येषु द्रव्येषु भूत्वा परस्परं व्यावृत्तिमपि करोति व्यावृत्तिं कारयति इति व्यावर्तकः अतः नित्यद्रव्यवृत्तित्वेऽपि व्यावर्तकत्वं विशेषस्य स्वरूपम् विशेषः पृथिव्यादिचतुष्टय परमाणुषु एवं आकाशादिपञ्चके च भवति अतः नित्यद्रव्यवृत्तित्वं साधितं भवति तेन कारणेन एव नित्यद्रव्यवृत्तयः व्यावर्तकाः विशेषाः इति कथ्यन्ते किञ्च एषः विशेषः नित्यद्रव्येषु भवति अनित्येषु न नित्यद्रव्याणि च असङ्ख्यातानि पृथिवी जलं तेजः वायुः एतेषां परमाणवः नित्यद्रव्याणि एवमेव आकाशादि पञ्चकम् तान्यपि नित्यद्रव्याणि तेषामपि नाशो नास्ति तत् कथम् इत्यादिकं वयम् अग्रे पश्यामः अतः इमानि नित्यद्रव्यवृत्तीनि एवम् अनेकानि च विशेषस्य अन्तो नास्ति नित्यद्रव्यस्य अन्तः नास्ति अतः विशेषस्यापि अन्तः न भवति नित्यद्रव्याणि बहूनि भवन्ति असङ्ख्यातानि भवन्ति अतः विशेषः अपि तदाधारेण असङ्ख्याः एव अतः अनन्ता एव नित्यद्रव्यवृत्तयो विशेषास्त्वनन्ता एव एकवारम् अस्य विषयस्य आलोडनं कुर्वन्तु कदाचित् पुनः प्रश्नः भवति चेदपि
कस्यापि प्रश्नः सन्देहः वर्तते चेत् प्रष्टुमर्हति। कोऽपि प्रश्नः कस्यापि कदाचित् मध्ये अनन्तरं भवति चेदपि वाट्सप् द्वारा भवन्तः ध्वनिसन्देशरूपेणापि प्रेषयितुमर्हन्ति। अस्तु महोदय, नमो नमः। नमस्ते, धन्यवादः महोदय, नमस्कारः। क्षम्यताम्, आगामि वर्गादारभ्य कथमपि तत् हैण्ड्औट्स् योजयामः, पूर्वमेव किञ्चित् आम् आम्, योजयामः। अस्तु महोदय, धन्यवादः। धन्यवादः महोदय, नमस्कारः।